हरिहर। प्रेम चोलिए करावली शंकर महादेव की, सच्चे दरबार की, सद्गुरुदेव भगवान की, पूजन गुरु माता जी की, माता कामाख्या की। नमः पार्वती पतये, हर हर महा। अरे आ जाएंगे। ये नया कैमरा लगा है, कहाँ आ रहा है? आ जा, इधर ही बैठ जा। ॐ स्वस्ति श्री गणेशाय नमः, श्री वेदपुरुषाय नमः, श्री सरस्वत्यै नमः, श्री गुरुचरणकमलेभ्यो नमः। ॐ मङ्गलं भगवान् विष्णुर्मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ शरण्ये त्र्यम्बके गौरी नारायणी नमोस्ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। श्रीगुरुभ्यो नमः। अनन्तकोटि नमस्कारान् समर्पयामि। शुद्धीकरणं पवित्रा पवित्रो वा सर्वावस्थाङ्गितो विवाय सुरेत् पुण्डरीकाकिन्दवाय रातजे पुण्डरीकाक्ष पुनातु पुनातु पुण्डरीकाक्षः। तिराचमनम् ॐ केशवाय नमः, केशवो मां पुनातु। ॐ नारायणाय नमः, नारायणो मां पुनातु। ॐ माधवाय नमः, मां पुनातु। हस्तो प्रक्षाल्य ऋषिकेशाय नमः, गोविन्दाय नमो नमः। आसन शुद्धि पृथ्वी त्वार्ता लोका देवी तं विष्णुर्ता तुञ्जधारे मां देवी पवित्रं कुरु चासन। स्वस्ति तिलकधारणम् आदित्या वशुभो रुद्रा विश्वे देवा मरुदृढः तिलकं तु प्रयच्छन्तु धर्मकामार्थसिद्धये। हस्तो प्रक्षाल्य हस्ते पुष्पाणि गृहीत्वा भद्रसूक्तं पठेयुः। हरिः ओं माभद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रास्तिरैरङ्गैः तस्तनो विवशेमहि देवहितं जदायुः। शतमिन्नु शरदो अन्ति देवा जत्रान् शिखरा जयसन्तनो नाम पुत्रासोऽत्र भवन्ति मानो मध्यायैरिगतायुर्गन्तोः अदितिर्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिजातमदितिजनित्वम् द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः त्र्यम्बकं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। श्रीमन्महागणाधिपतये नमः। वामहस्ते अक्षतान् गृहीत्वा पृथक् पृथक् देवानां स्मरणं कारयेत। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां उमामहेश्वराभ्यां नमः। वाडीर्नगर्भाभ्यां नमः। सचीपुरन्द्राभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्री यज्ञनारायणाय नमः। एतत्कर्म प्रधान देवताभ्यो नमः। अथ नमस्कृत्यं वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकालेषु सर्वदा विनायकं गुरुं भानु ब्रह्मा विष्णुमहेश्वरा सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये। सिद्धिसहिताय श्रीमन्महागणाधिपतये नमः। संकल्पः। हरिः ओं विष्णुर्विष्णुर्विष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य द्विब्राह्मणोन्निद्विप्रारार्धे त्रिचत्वाराकल्पे युगसन्दृष्टान्तमे युगे कलियुगे कलितं चरणे जम्बूद्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्यावर्तान्तर्गत उत्तरदेशान्तर्गत कानपुरमण्डलान्तर्गते करौली ग्रामाख्ये त्रिलौकुताश्रम परिसरे गुरु सान्निध्ये प्रभवादि षष्टि संवत्सराणां मध्ये नलनाम्नि संवत्सरे मासोत्तमे मासे फाल्गुन मासे शुभे शुक्लपक्षे अद्यव्रतन्यां सप्तमीयां महापुण्यतिवासरेः शनिवार वासरे शुभयोगे शुभकरणे शुभराशिस्ते सूर्ये शुभराशिस्ते चंद्रे देवगुरु यथा यथा स्थाने से सुदत्युं ग्रहगण गुरुते तद्दिष्टायां सुपुण्यवेलायां गोत्रः श्रमाहं पूज्य श्री राधा रमण मिश्र महाभागानां पूज्य श्री गुरुमातुभयो सान्निध्ये उभयोः वत्स गोत्रोत्पन्नोऽहं परम पूजन श्री करौली शंकर गुरुदेव नाम निजमानस्य प्रतिनिधिभूतोऽहं ब्राह्मणद्वारेण ममात्मनः श्रुति स्मृति प्राणोक्त पुण्यफल प्राप्त्यर्थं प्राप्त लक्ष्मी प्राप्त्यर्थं चिरकासन्नक्षणार्थं वेदोक्त शास्त्रोक्त पुराणोक्त तंत्रोक्त पुण्यफल प्राप्त्यर्थं कायिक वाचिक मानसिक सांसारिक सर्वदोषवृत्त्यर्थं धर्मार्थ काम मोक्षात् चतुर्विध पुरुषार्थ संशय द्वारा आदैविकाद् भौतिक आध्यात्मिक त्रिदाभूषमनार्थं भगवतः श्याम सदा शिव रुद्रदेवता प्रसन्नार्थं भगवती राजराजेश्वरी मां कामाख्या देव्याः चरण कृपा प्रसाद प्राप्त्यर्थं मध्यदिने हवनं पूजनं करिष्ये च वयं करिष्यामः। संकल्पं सिद्धिरस्तु सिद्धिरस्तु संकल्पः। हस्ते पुष्पाणि गृहीत्वा पृथिवी ध्यानं महीद्योः पृथिवी जनैमं जम्मिभिक्षतां मा प्रपितानो भदीमभिः। पृथिव्यै नमः। ध्याये ध्यानार्थे पुष्पाणि।